नाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां बलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः। इष्टिपसंख्यानवति शुद्धगणाविवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। अस्तु, परिभाषासूत्रम् अधिकृत्य चर्चा प्रारब्धा आसीत्, तामेव अनुवर्तयामः। परिभाषा नाम का अस्ति? परिभाषा या विधिं उपस्करोति खलु, विधिसूत्रस्य सहायभूतं तिष्ठति यत् तत्सूत्रं परिभाषासूत्रम् इति उच्यते। विधिसूत्रस्य परितः इयं भाषते इति कृत्वा अस्य परिभाषा इति नाम। तत्र प्रधानं षट्सु सूत्रेषु विधिसूत्रम्। एवं स्थिते अन्येषां सूत्राणां किं स्थानम् इति चेत् एते तानि सर्वाण्यपि सूत्राणि परिचारकरूपेण परिचरन्ति इति विध्युपकारकत्वं सर्वेषां सूत्राणां, संज्ञासूत्रस्य संज्ञासूत्रस्य नियमसूत्रस्य अतिदेशसूत्रस्य इति कृत्वा एवं च संज्ञासूत्रमिदानीं विहितं। तदनन्तरं परिभाषासूत्रं सूत्रकारः सूत्रयति। इको गुणवृद्धि इति परिभाषासूत्रम्। सा इयं परिभाषा अर्थोपस्थापिका पदोपस्थापिका इति चर्चिता पूर्वम्। क्वचित् सूत्रेषु अर्थम् उपस्थापयति, क्वचित् सूत्रेषु पदमेव उपस्थापयति, एकं पदं तावदुपस्थापयति इति द्विविधा। परिभाषाणां प्रकाराः अपि वर्णिताः। वाचनिकाः काचन परिभाषाः सन्ति, ज्ञापकसिद्धाः काचन, न्यायसिद्धाश्च इति। एवं विधिसूत्रं तावत् प्रधानं भवति, तस्य विध्युपकारकाणि सर्वाण्यपि सूत्राणि संज्ञा परिभाषा नियमः अतिदेशः अधिकारः इति। एवं स्थिते इमां परिभाषां पश्यन्तु। कायं परिभाषा? इको गुणवृद्धि इति परिभाषा। वृत्तिं पठामः आदौ। इको गुणवृद्धि परिभाषा इयं स्थानिनियमार्थ अनियमप्रसंगे नियमो विधीयते। वृद्धिगुणौ स्वसंज्ञया शिष्यमाणौ इक एव स्थाने वेदितव्यौ इति वृत्तिः। परिभाषा इयम् इति आदौ वृत्तिकारः वदति। इकः इति एकं पदं, गुणवृद्धि इति अपरं पदम्। इकः इति यत् पदमस्ति तत् किं विभक्त्यन्तं पदमिदम्? इकः षष्ठी विभक्ति। तत्रैव दोषः। इकः इति प्रथमान्तं पदम्। इकः इति षष्ठ्यन्तस्य पदस्य अनुकरणं प्रथमान्तं पदम्। इक् इति मूलं पदं, तस्य षष्ठी विभक्तौ किं भवति? इकः इति भवति। तस्य अनुकरणं क्रियते इकः इति। इकः षष्ठ्यन्तस्य पदस्य अनुकरणमिदं। प्रथमान्तं, प्रथमा एकवचनं, प्रथमा विभक्तौ एकवचनम्, इकः इति। गुणवृद्धि इति गुणवृद्धि प्रथमा द्विवचनं। कः समासः गुणवृद्धि इत्यत्र? इतरेतर द्वन्द्वसमासः, इतरेतरयोगद्वन्द्वसमासः। गुणश्च वृद्धिश्च इति गुणवृद्धि इति। एवम् इकः गुणवृद्धि। इदानीं गुणः इति पदं, वृद्धिः इति पदं पूर्वस्मादपि सूत्रात् आगच्छति वा न वा?
अनुवर्तते वा न वा? अनुवर्तते। अनुवर्तते। एवं पूर्वस्मादेव सूत्रात् गुण इति पदस्य अनुवृत्तिरस्ति, वृद्धिशब्दस्यापि अनुवृत्तिः अस्ति। एवं स्थिते पुनः गुणवृद्धिग्रहणं किमर्थं करोति इति एकः प्रश्नः आयाति। उपरितनसूत्रेषु तावत् सूत्रयोः गुणपदं वृद्धिपदं च अस्ति एव। तस्य अनुवर्तनादेव इष्टसिद्धौ सति पुनः किमर्थं गुणवृद्धि इति पठति सूत्रकारः? एवं शङ्का स्यात्। इदानीं चिन्तनं करणीयं, किमर्थं पुनः गुणवृद्धि ग्रहणं करोति? किं वृद्धिपदस्य अनुवृत्तिः यदि प्रथमसूत्रात् आयाति चेत् द्वितीये सूत्रे अपि वृद्धिशब्दस्य उपस्थितिर्भवति वा न वा? अष्टाध्यायी अस्ति वा? सर्वे पश्यन्तु एकवारं। वृद्धिरादैत्, तदनन्तरं किं सूत्रम्? गुणः। तृतीयं सूत्रम् इको गुणवृद्धिः। इदानीं वृद्धिरादैत् इति सूत्रात् वृद्धिः इति यदि पदम् अनुवर्तते इको गुणवृद्धिः इति सूत्रे, तर्हि द्वितीये सूत्रे अपि वृद्धिः इति पदस्य उपस्थितिः अस्ति वा न वा? नास्ति। भवेत् खलु। यदि उपरितनात् सूत्रादेव वृद्धि इति शब्दस्य अनुवृत्तिः भवति चेत् द्वितीये अपि सूत्रे तस्य उपस्थितिर्भवति। तथा सति किं भवति? अदेङ् अकार एकार ओकाराणां गुणः इति संज्ञा, वृद्धिः इति संज्ञा च भवति खलु। इति यदि कश्चन वदेत् तं प्रति उच्यते एवं नास्ति। पूर्वस्मात् सूत्रात् न अनुवर्तते वृद्धिपदं, पूर्वस्मात् सूत्रात् न अनुवर्तते गुण इति पदम् इति कृत्वा अत्र गुणवृद्धिपदस्य किम् उपन्यासः न कृतः। किन्तु पूर्वस्मात् सूत्रात् अनुवर्तते एव, तर्हि अनुवर्तने सति दोषः भवति। अदेङ्गुणः इत्यत्र वृद्धिसंज्ञापि अदेङ्गां स्यात् इति चेत् तत्र तथा न तिष्ठते। नाम यत्र अनुवर्तन्ते च नाम विधयः न च अनुवर्तनात् भवन्ति, किं तर्हि प्रयत्नात् यत्नात् भवन्ति इति व्याख्यानं कृतं भाष्यकारेण। महाभाष्ये एकं वाक्यं वर्तते यत्र इदमुच्यते, अनुवर्तन्ते च नाम विधयः न च अनुवर्तनात् भवन्ति। किं तर्हि यत्नात् भवन्ति। केवलम् अनुवृत्तिरस्ति इति वचनमात्रेण सर्वमिष्टं न सिद्ध्यति। अनुवर्तनार्थं कश्चन यत्नः करणीयः भवति। च इति चकारस्य प्रयोगः अथवा स्वरितत्वप्रतिज्ञानम् एवं यदि क्रियते चेत् तर्हि अग्रे अनुवर्तते। नो चेत् अनुवृत्तिरस्ति इति कारणेन सर्वत्र अनुवृत्तिः इति वक्तुं न शक्यते। अनुवर्तन्ते च नाम विधयः न च अनुवर्तनात् भवन्ति। किं तर्हि यत्नात् भवन्ति। यदि अदेङ् अकार एकार ओकाराणाम् अदेङ्गां गुणः संज्ञा, गुण इति संज्ञा, एवमेव वृद्धिसंज्ञा च अपेक्षिता चेत् तर्हि अदेङ् गुणश्च इति करणीयम्। तदा एव पूर्वस्मात् सूत्रात् वृद्धिपदम् अनुवर्तते, नो चेत् न अनुवर्तते। अदेङ् गुणश्च इति वक्तव्यम्। यत्र इष्यते संज्ञाद्वयं तत्र चकारं करोति। उदाहरणार्थं गतिश्च इति एकं सूत्रमस्ति। गतिश्च प्रादीनाम् उपसर्गसंज्ञा च भवति, गतिसंज्ञा च अस्ति, अतः गतिः च इति करोति, चकारं करोति। एवं ये जो चकार होगा तो पहले सूत्र से वो अनुवर्तनम होगा, अनुवर्तन होगा। ये जो विधि कौन सा सूत्र से या कौन सा वार्तिक से, कौन सा वार्तिक में बताया गया? व्याख्यान जो है ये अनुवर्तन्ते च नाम विधयः न च अनुवर्तनात् भवन्ति, किं तर्हि यत्नात् भवन्ति। ये जो वाक्य के समूह है, ये चर्चा जो है महाभाष्यकार जो है पतंजलि, तो उन्होंने अपने महाभाष्य में 5वें अध्याय के दूसरे पाद उसमें इसको चर्चित किया है। धान्यानां भवने क्षेत्रे खै व्रीहिशाल्योर्ढक, उस सूत्र में इसकी चर्चा होती है। तो अनुवृत्ति जो शब्द है, अनुवृत्ति जो हम जो कह देते हैं, तो इसकी अनुवृत्ति यहाँ तक है, उसकी अनुवृत्ति वहां तक है, ऐसे कह देते हैं।
तो वहां हाँ आपको जरूर ये लक्ष्य में होना चाहिए कि वहां कुछ यत्न जरूर करते हैं सूत्र का, बिना यत्न किए हाँ अनुवृत्ति नहीं होती। कुछ यत्न जरूर करते हैं, चकार का यत्न करते हैं या कुछ प्रसंग का, हाँ या स्वरितत्व का प्रतिज्ञान करते हैं। स्वरितत्व एक यत्न है, दूसरा यत्न जो है हाँ चकार। तो ऐसे अच्छा कुछ हाँ हाँ करेंगे तो अनुवृत्ति होती है। केवल अनुवृत्ति इतने हाँ कहने मात्र से नहीं होती। स्वरितत्व स्वरितत्व अच वर्ण को स्वरितत्व होता है, उससे कौन सा शब्द अनुवर्तनम होगा वो कैसे मालूम पड़ेगा? हाँ, तो वो व्याख्यान से, यहाँ इस पद व्याख्यान में से। ये अच्छा स्वर जो है ये स्वरितत्व क्या है। हाँ हाँ ओके एकं निमिषम्, एकं निमिषम्। ठीक। हरि ओम्, श्रूयते वा? आं महोदय। आम् आम् क्षम्यतां क्षम्यताम्। एवं च अत्र वृद्धि इति पदं पूर्वस्मादपि सूत्रात् अनुवर्तते। मध्ये अदेङ् गुणः इत्यस्मिन् सूत्रे उपविशति वा, उपविष्टे सति दोषः भवति वा इति न आपादनीयम्। उपविष्टे सत्यपि तत्र दोषः नास्ति। कुतः? तत्र चकारस्य अकरणात् तत्र वाक्ये अन्वयः तस्य न भवति, वृद्धिशब्दस्य उत्तरत्र अनुवर्तते। एवं च गुणः इति पदमपि अनुवर्तते पूर्वस्मात् सूत्रात्, वृद्धिरिति पदमपि अनुवर्तते अत्र। तर्हि मध्ये दोषः भवति चेत् इति न, तत्र यत् अनुवर्तनं यदस्ति तत् मण्डूकप्लुतगतिः इति काचित् गतिविशेषः शास्त्रे अङ्गीकृतः वर्तते। मण्डूकप्लुतगतिः इति श्रुतं स्यात्। आम् आम् हा, मण्डूकः यथा उत्प्लुत्य गच्छति, एवं अनुवृत्तिः अपि अथवा अधिकारोऽपि सूत्रं किञ्चित् क्वचित् सूत्रं विहाय तं सूत्रम् नाम गुणसूत्रम् उत्प्लुत्य गच्छति, तं विहाय जम्प् करोति एवं उत्प्लवनं करोति। एवं च अदेङ् गुणः इति सूत्रम् उत्प्लुत्य इको गुणवृद्धि इति सूत्रे प्रविशति वृद्धि इति पदं। गुणः इति पदमपि अनुवर्तते। इदानीम् इकः इति षष्ठ्यन्तस्य अनुकरणं प्रथमान्तं पदम् इकः, अन्यत् गुणः वृद्धिः इति अनुवृत्तिपदम्, अनुवृत्तौ गुणः इति एकं पदं, वृद्धिः इति एकं पदम्, अपरम् अत्र गुणवृद्धि इति प्रथमाद्विवचनान्तम् एकं पदम् इति एवमस्ति। इकः गुणः वृद्धिः गुणवृद्धिः एवमस्ति। अरे तत्र गुणः वृद्धिः इति पूर्वस्मादेव सूत्रात् अनुवर्तते, पुनः किमर्थं करोति? एतत् सर्वम् अग्रे तत् स्फुटीभवति। इदानीं परिभाषा इयम् इति व्याख्यानं करोति। एतावत्पर्यन्तम् अवगतं वा? अत्र किं किम् अनुवर्तते, कथम् अनुवर्तते, किमर्थम् अनुवर्तते इति अग्रे वदामि। महोदय, इकः इति प्रथमा विभक्त्यन्तं कथं स्पष्टं नहि? न, तद् भवति किमर्थम् एवम् इति स्फुटी भविष्यति। इदानीम् एतदस्ति, इदम् अवधेयम्। इदं तावत् प्रथमान्तं पदम् इकः इति, गुणवृद्धि इति प्रथमाद्विवचनान्तं पदं, गुणः इति एकं पदं, वृद्धिः इति एकं पदम्। एतत् सर्वमस्ति अस्मिन् सूत्रे। एतत् सर्वमस्ति। परिभाषा इयम् इति आदौ वृत्तिकारः परिभाषा इयं सूत्रम् इदम् अथवा इदं सूत्रं यदस्ति तत् परिभाषासूत्रम् इति व्याख्यानं करोति। तत् कथं भवति, इकः इति षष्ठ्यन्तस्य पदस्य अनुकरणं किमर्थं कृतम् इत्यादि सर्वम् इदानीं स्पष्टीभवति। परिभाषा इयम् इति वदति। परिभाषा किं करोति? यत्र स्थानिविषये नियमः नास्ति, कस्मिन् स्थाने गुणः भवेत्, कस्मिंश्च स्थाने वृद्धिर्भवेत् इति यत्र स्थानिनः यदा नियमः न भवति, अथवा स्थानिविषये यदि नियमः न भवति, तदा किं करोति? नियमनार्थम् इदं सूत्रं गच्छति। अतः स्थानिनियमार्थ इति उच्यते। परिभाषायाः लक्षणम् इदानीं व्याख्यानं करोति। परिभाषासूत्रम् इत्युक्तं परिभाषा कथम्? अनियमप्रसङ्गे नियमो विधीयते इति।
अनियमे नियमकारी परिभाषा इति उच्यते खलु? अनियमे नियमकारिणी परिभाषा इति। अनियमप्रसङ्गे नियमः विधीयते अनेन सूत्रेण इति। इदानीं गुणवृद्धि इति प्रथमाद्विवचनान्तं, गुणः वृद्धिः इति पूर्वस्मात् सूत्रात् अनुवर्तते इत्युक्तं मया खलु। इदानीम् इकः इति गुणवृद्धि इति एवं योजनीयम् अस्माभिः। सूत्रे इकः इति ब्रैकेट्स् इति गुणवृद्धि इति एवं योजनीयम्। इदानीं किं भवति? इति शब्दस्य महिम्ना किं भवति? यत्र यत्र इतिकरणं भवति, इति शब्दस्य प्रयोगः भवति, तर्हि लोके किं भवति इतिकरणेन? इदानीम् अहं वदामि, बालकः, बालकः इति वक्तव्यम् आसीत्, मया बालडः इति उक्तम्। इदानीं मया यदुच्चारितं बालडः इति तम् अन्यः अनुकरोति। अयं पुरुषः वैष्णवः बालक इति प्रयोक्तव्ये बालडः इति वदति इति। बालडः इति अस्य अनुकरणस्य शब्दस्य कः अर्थः? अर्थविषये न शब्दविषये गच्छति। किं किं भवति? यत्र यत्र इतिकरणं भवति, यदा वयम् इति शब्दं नाम इति शब्दस्य प्रयोगं कुर्मः, तर्हि किं भवति? इतिकरणस्य काचित् विशेषा शक्तिः वर्तते। का सा शक्तिः इति चेत्, शब्दस्य किं प्रयोजनम् अथवा शब्दस्य मूलं स्वरूपं किं भवति? अर्थं प्रत्याययति खलु। शब्दस्य मुख्यं प्रयोजनं किम्? अर्थप्रत्यायनं। नाम शब्दः ध्वन्यात्मको भवति, अर्थश्च तस्य भवति। अयं शब्दः अर्थस्य वाचकः भवति। एवं वाच्यवाचकभावसम्बन्धः शब्दस्य अर्थस्य अनयोर्मध्ये भवति खलु। इति शब्दः किं करोति? इति शब्दः इदानीम् अयं वाच्यवाचकभावसम्बन्धः अभेदरूपेण तिष्ठति। अभेदरूपेण इत्युक्ते इदानीं वयं पुस्तकम् इति वदामः। पुस्तकम् पुस्तकम् इति मया ध्वनिः कृता। पुस्तकम्, पकारः उकारः सकारः एवं ध्वन्यात्मकः कश्चन मया उच्चारणं, कश्चन शब्दः उच्चारितः मया। उच्चारितः शब्दः किं करोति? श्रोतॄणां मनसि पुस्तकम् इति अर्थरूपं प्रत्याययति खलु। मया तावत् उच्चारणं किं कृतं? पुस्तकम् इति ध्वनेः उच्चारणं कृतं। श्रोतॄणां मनसि बुद्धौ किं भवति? ध्वन्यात्मकौ भवति वा अथवा कश्चन पदार्थरूपः अवभासते वा? पदार्थस्य अवभासः भवति, न तु ध्वनिरूपस्य अवभासः बुद्धौ भवति। इत्युक्ते शब्दस्य उच्चारणमात्रेण तत्र अर्थस्य अभेदरूपेण तत्र प्रत्यायनं भवति। शब्दः शब्दभिन्नं पदार्थं प्रत्याययति, एवं खलु। शब्दस्य उच्चारणं भवति, शब्दस्य उच्चारणमात्रेण अर्थस्य प्रत्यायनं भवति। इत्युक्ते शब्दे अर्थे च भेदः नास्ति इति अस्माकं बुद्धिः खलु। इति शब्दस्य प्रयोगमात्रेण किं भवति? शब्दार्थयोर्मध्ये भेदः भवति। इदानीम् इति शब्दस्य प्रयोगमात्रेण शब्दः स्वरूपे तिष्ठति, नाम ध्वनिरूपे तिष्ठति, अर्थस्य प्रत्यायनं न भवति। अहं बालकः इति वक्तव्ये बालडः इति मया उक्तम्। मया बालकः इति प्रयोक्तव्ये बालकः इति प्रयोक्तव्ये बालडः इत्युक्तम्। इदानीं मम उच्चारितस्य बालडः इति शब्दस्य कः अर्थः? बालकः इत्येव अर्थः। इदानीं बालकपदार्थः शरीरवान् कः कश्चित् भवति बालकः, स एव अर्थः। तम् अनुकरोति, मम वचनम् अनुकरोति कश्चन। सः किं वदति? वैष्णवः बालकः इति प्रयोक्तव्ये बालडः इति प्रयुङ्क्ते इति। इदानीं तस्य द्वितीयस्य बालडः इति अनुकरोति, बालडः इति वदति। इति शब्दस्य प्रयोगेण
किं भवति इदानीं? शब्द एव अर्थः भवति, न तु शब्दात् बालकरूपस्य अर्थस्य प्रत्यायनं भवति। एवं खलु? अवगम्यते वा? आम न पूर्णतया स्पष्टम् हाँ, इति एक बार इदानीं हिंदी में बता सकते हैं ये जो जी कॉन्सेप्ट जी को? जी जी इति इति न स्पष्टम्। एक किं भवति, शब्दः अर्थः इति अभिन्नौ। शब्द और अर्थ जो होते हैं वो दोनों भिन्न नहीं होते हैं, वस्तुतः ये दोनों अलग अलग पदार्थ। शब्द जो है वो ध्वन्यात्मक होता है, अर्थ जो है वो पदार्थ रूप होता है। तो ये दोनों अलग अलग होते हैं, उसमें हम एकात्म भाव कर देते हैं। शब्द और अर्थ दो अलग अलग वस्तु नहीं है, तो एक ही वस्तु है। हमने लोक में इसका ऐसे ही हर एक वस्तु का एक एक शब्द से उसका हम प्रत्यायन करते हैं। जैसे पुस्तक कहते हैं, लेखनी कह देते हैं, पेंसिल, कलम, ऐसे जितने भी पदार्थ हैं उन सभी शब्द पदार्थों के लिए एक एक नामकरण करते चले जाते हैं, ताकि हमें उस पदार्थ का सुलभ रूप से ज्ञान हो, है ना। शब्दों से उसका व्यवहार करते हैं। तो हमने क्या किया, वैसे पदार्थ तो अलग है, ध्वनि रूप शब्द अलग है, तो उन ध्वनि में, उस ध्वनि में और उस पदार्थ में तादात्म्य भाव कर दिया हमने। तो जब भी हम एक बार उसका शब्द का संकेत ग्रह हो जाए, तो पहले तो हमें पता नहीं था कि किसको गाय कहते हैं। हाँ, तो किसी एक व्यक्ति ने आकर कहा कि देखो ये जो पदार्थ है ना, सिंग वाला, ये सब कुछ जो उसकी पूंछ है, इसके ऐसा ऐसा है, लक्षण है, तो ये सारे लक्षण वाला जो पशु है उसको हम गाय कहते हैं। तो ये एक बार हमें संकेत ग्रह हो गया कि इसको गाय कहते हैं। अस्य पदार्थस्य अथवा अस्य पशोः गौः इति संज्ञा। एक बार ऐसा एक प्रत्यायन हो जाए तो उसके बाद हमें सदा क्या बुद्धि होती है, जब जब भी हम गौः कहते हैं तब तब उस पशु का स्मरण हो जाता है, बुद्धि में उसका एक चित्र आ जाता है, गौः का चित्र आ जाता है ना। हमें कभी भी गकार और औकार विसर्ग का प्रत्यय नहीं होता है। जब जब भी हम गौः ये शब्द कहते हैं तब तब उसका उस पशु का प्रत्यायन होता है, न तो ध्वन्यात्मक शब्द का, है ना। तो ये स्वरूप है अर्थ और शब्द का। शब्दार्थस्य मध्ये अयं संबंधः वाच्यवाचक भाव संबंधः। शब्दः वाचकः, अर्थः वाच्यः। परंतु अगर इसको हमें तोड़ना हो, ये जो संबंध जो अभिन्न रूप से अब एकात्म भाव हो चुका है इन दोनों का, अगर इसको तोड़ना हो तो हम क्या करते हैं, इति शब्द का प्रयोग कर देते हैं। अच्छा, इति शब्द का प्रयोग करते ही क्या हो जाता है, शब्द अलग अर्थ अलग हो जाता है। इति शब्द का ये स्वभाव है, जो मूल स्वरूप में है उसको तोड़ देते हैं। शब्द शब्द रूप में स्थित हो जाता है, अर्थ अलग हो जाता है ना। जैसे हम इस व्यक्ति ने गौः इति आह अथवा गौः ऐसे कहा। हाँ, गौः ऐसे कहा का मतलब क्या, गो कहा ये नहीं होगा, गौः ऐसा कहा मतलब गौः इस रूप से ध्वनि किया, ये अर्थ निकलता है ना। अर्थ का प्रत्यय नहीं होगा जब ऐसा ऐसे शब्द का प्रयोग करेंगे। ऐसे संस्कृत में इति शब्द का प्रयोग करने से, संस्कृत में इति शब्द का प्रयोग करेंगे तो वो क्या कर देता है, अर्थ को बाहर करके शब्द को अपने स्वरूप में, यानी ध्वन्यात्मक जो शब्द का अपना स्वरूप है उसमें उपस्थापित कर देता है इति शब्द का प्रयोग। हाँ, तो अभी इकः इति कहेंगे तो क्या होगा, ये इकः इकः वो षष्ठ्यंत शब्द है, ऐसा होगा। हाँ, शब्द बोल रहे हैं, इकः शब्द, इकः इति षष्ठ्यंतम पदम इति अर्थ। गुणवृद्धि इति कहेंगे तो क्या होगा, गुण और वृद्धि ये जो शब्द इति शब्द, गुणवृद्धि इति शब्दौ इत्यर्थः। हाँ, गुणवृद्धि इति गुणवृद्धि कहेंगे तो क्या होगा, गुणवृद्धि इति शब्दौ
इति गुणवृद्धि उसका इति अर्थ गुणवृद्धि, हाँ इति गुणवृद्धि, तो गुणवृद्धि तस्य अर्थ इति या गुणवृद्धि, हाँ, अर्थात जो गुण है और वृद्धि है, हाँ, गुण होता है ऐसा कहकर जो गुण है, वृद्धि होती है ऐसा कहकर जो वृद्धि है, ये अर्थ निकले। गुणाति शब्दम उच्चार्य यत्र गुणः वृद्धिः भवति इति शब्दम वृद्धि शब्दम उच्चार्य यत्र वृद्धिः तत्र इयं परिभाषा इकः इत्यर्थः। अवगतं वा? स्फुटीभवति, चिन्ता मास्तु। इदानीं वृद्धिगुणौ स्वसंज्ञया इति उच्यते, तत् कथं भवति इति पश्यामः। परिभाषा इयम् इति वदति सूत्रकारः। परिभाषा इदं सूत्रं तावत् परिभाषासूत्रम्। परिभाषासूत्रम् इति कथं निर्णयः? आदौ तावत् संज्ञासूत्रं वा भवेत्, विधिसूत्रं वा भवेत्। यथा भवद्भिः श्रवणमात्रेण इकः इति षष्ठ्यन्तस्य श्रवणमात्रेण अस्माभिः किं ज्ञातम्? इदं तावत् गुणवृद्धि इकः स्थाने भवति इति आदौ अर्थः भवति खलु? एवम् इकः इति यावत्पर्यन्तं प्रथमान्तं पदम् इति न व्याख्यातं तावत्पर्यन्तं सर्वेषां श्रोतॄणां मनसि, अध्येतॄणां मनसि किम् आसीत्? इकः इति षष्ठ्यन्तं खलु? तो षष्ठ्यन्तस्य को अर्थः? इकः स्थाने इत्यर्थः। गुणवृद्धि प्रथमाद्विवचनं, गुणवृद्धि भवतः कस्य स्थाने? इकः स्थाने। तर्हि इदं विधिसूत्रं वा परिभाषासूत्रं वा? विधिसूत्रमिव भाति खलु? विधिसूत्रमिव भाति। एवं विधिसूत्रस्य भासे सत्यपि कथं भवद्भिः परिभाषा इयम् इति व्याख्यातम्? प्रश्नः तदत्र अस्ति। वृत्तेः व्याख्यानं परिभाषेयम् इत्युक्तं। कथम्? इदं षट्प्रकारकेषु सूत्रेषु परिभाषासूत्रं कथं तदाह परिभाषेयम्? कुतो न विधिः? किमर्थं न विधिः? दृश्यते च षष्ठी इकः इति, षष्ठी विभक्तिः श्रूयते इकः स्थाने इति। इकः स्थाने गुणवृद्धि भवतः। तर्हि इति विधिसूत्रं खलु? इदं सूत्रं विधिसूत्रं खलु भवति? कथं परिभाषा इति प्रश्नस्य आशयः। तस्य उत्तरम् उच्यते नेदं विधिसूत्रम्, इदं विधिसूत्रं नास्ति। तर्हि कुतः? विधिसूत्रं तावत् गुणस्य विधानम् अथवा वृद्धेः विधानम् अन्यत्र कृतमेव अस्ति। वृद्धिगुणयोः अन्येन सार्वधातुक आर्धधातुकयोः मृजेर्वृद्धिः इत्यादि सूत्रैः तावत् गुणवृद्ध्योः विधानात् इदं विधिसूत्रं नास्ति। अरे तत्सूत्रं यत्र उच्यते ततः अन्यत्र इदं सूत्रं विधायकं स्यात्। उदाहरणार्थं मृजेः वृद्धिः इत्युक्तं, मृज इति धातोः वृद्धिर्भवति इत्युक्तम्। अन्येषां धातूनां वृद्धिविधानम् अनेन सूत्रेण भवतु, न च तेभ्यः अन्यत्र विधानार्थम् एतत् स्यात् न अत्रैव। तर्हि उच्यते एवं हि पुनः गुणवृद्धिविधानम् अनर्थकं स्यात्। यदि अस्मिन् सूत्रे इकः इति एकमेव पदं स्यात्, इकः इति एकं पदं करोतु। यदि इदं विधिसूत्रमेव इष्टं स्यात् सूत्रकारस्य, तर्हि सूत्रकारः किं करोति? इकः इति पदं स्थापयति, न तु इको गुणवृद्धि इति एतत् सर्वम्। इकः इति पदं भवति। इकः इत्यस्य को अर्थः? इकः स्थाने इति। उपैतनात् सूत्रात् वृद्धि इति पदं गुणः इति पदम् अनुवर्तते। इकः स्थाने गुणवृद्धिः भवतः। सर्वमिष्टं सिद्धं भवति खलु? पुनः गुणवृद्धिः इति किमर्थं करोति? पुनः गुणवृद्धिः इति कारणात् इदं विधिसूत्रं न इति अवगम्यते। यदि इदं विधिसूत्रमेव अभिप्रेतं सूत्रकारस्य, तर्हि पुनः गुणवृद्धिकरणं नैव करोति सः। पूर्वस्मादेव सूत्रादनुवर्तते। इकः इति एकं पदं रचयतु अत्र सूत्रे। इकः स्थाने। किम् इकः स्थाने? गुणः वृद्धिः च। पूर्वस्मात् सूत्रादनुवर्तते। पुनः गुणवृद्धिः इति पदं सूत्रकारः उपन्यस्यति।
तेन किं ज्ञायते अस्य अत्र सूत्रकारस्य किमपि अन्यदेव अभिप्रायः अन्यः एव अभिप्रायः वर्तते गुणवृद्धिविधानम् इकः स्थाने इति विधिसूत्ररूपेण अस्य नास्ति विनियोगः इति ज्ञायते। अन्यच्च इदं विधिसूत्रं स्यात् इति भवतां प्रश्नस्य मूलं कारणं किम् आसीत्? इकः इति षष्ठ्यन्तमस्ति इति, परन्तु वस्तुस्थित्या इदं पदं षष्ठ्यन्तमेव नास्ति, न च इयं षष्ठी। इदं हि षष्ठ्यन्तस्य इकः इति पदस्य अनुकरणं प्रथमान्तं पदम्। इकः इति इत्यस्मिन् अर्थे इकः, इकः इति इत्यस्मिन् अर्थे इकः इति एकं प्रथमान्तं पदमिदम्। तो एवं च इदं विधिसूत्रं नास्ति। विधिसूत्राभावे अधिकारसूत्रमपि नास्ति। अन्यत्र कुत्रापि अस्य स्वरितत्वं वा किमपि न करोति इदं सूत्रकारः, अतः अधिकारसूत्रोऽपि नास्ति। विधेः अभावात् नियमः अपि न भवति। नियमः कुत्र भवति? यत्र विधिर्भवति। विधेः अधिप्रसक्तिः यत्र भवति तत्र नियमनं भवति। अतः इदं नियमसूत्रमपि नास्ति। न चापि संज्ञासूत्रम्। इकः अथवा इक् इति पदस्य गुणवृद्धि इति संज्ञाद्वयं भवति इति अपि वक्तुं न शक्यते। कुतः? वृद्धिशब्दस्य वृद्धिसंज्ञायाः गुणसंज्ञायाश्च विहितत्वात्, पूर्वमेव विहितत्वात् इदं सूत्रं संज्ञासूत्रमपि न भवितुं शक्यते। तर्हि आदेशसूत्रं वा अतिदेशसूत्रं वा किमपि भवति वा इदम् इति चेत् तदपि न भवति षष्ट्याः अभावात्। इकः इति यदि षष्ट्यन्तं पदं स्यात् तर्हि इदम् आदेशसूत्रम् अथवा अतिदेशसूत्रं वा भवितुं शक्यते स्म, परन्तु इदं प्रथमान्तं पदम् इकः इति। अतः षष्ठ्यभावात् अतिदेशसूत्रमपि न शक्यते कर्तुम्। अतिदेशसूत्रस्य किमपि एकं प्रयोजनं वदतु। अतिदिश्यते प्रयोजनं स्थाने अस्य अतिदेशः करणीयः। स्थानिवदादेशः अनल्विधो आद्यन्तवद् एकस्मिन् एकस्मिन् आद्यन्तवद् भवति, आदिवद् भवति, अन्तवच्च भवति। एकस्मिन्नेव पदार्थे आदिवद् व्यवहारः अन्तवद् व्यवहारः। एकस्यैव एकस्मिन् स्थानिनि योऽयम् आदेशः भवति स आदेशभूतः स्थानिवत् प्रवर्तते। स्थानिनः ये गुणाः भवन्ति तद् आदेशस्यापि भवन्ति इति एवं कृत्वा तत्र स्थान्यादेशभावः अथवा अन्येपि सर्वे व्यवहाराः तत्र षष्ठ्यभावात् अतिदेशसूत्रस्यापि अस्य अतिदेशसूत्रत्वम् अस्य नास्ति इति वर्णयति। एवं च किम् अवशिष्टं? परिशेषात् इयं परिभाषासूत्रम् इत्येव अवशिष्टं भवति। इको गुणवृद्धि इति सूत्रम् अतिदेशसूत्रमपि नास्ति, अधिकारसूत्रमपि नास्ति, संज्ञासूत्रमपि नास्ति, विधिसूत्रमपि नास्ति, नियमसूत्रमपि नास्ति। तर्हि किं? परिभाषासूत्रमेव। परिभाषा इयम् इति एतदर्थम् उक्तम्। कुतः? विद्यादीनाम् अभावात् अत्र परिभाषा एव इयम्। किं करोति? स्थानिनियमार्थः इत्युक्तम्। स्थानिनियमार्थः इत्यस्य न्यासे कश्चन किञ्चित् व्याख्यानं बहु सुन्दरमस्ति, पश्यन्तु। स्थानिनियमार्थः इति स्थानिनि नियमः इति स्थानिनियमः। तो स्थानिनि इति विषयसप्तमी, स्थानिविषये नियमः इत्यर्थः। अत्र नियमः कस्य भवति? आदेशस्य वा अथवा स्थानिनो वा इति चेत् स्थानिविषये नियमनं करोति। अस्मिन्नेव स्थाने गुणवृद्धि, नान्यस्मिन् स्थाने इत्यर्थः। इक एव स्थाने गुणवृद्धिः भवतः, अन्यस्य स्थाने न भवतः इति सूत्रस्य अर्थः। स्थान्यन्तरव्यवच्छेदेन एकत्र प्रवर्तनं सः अर्थः, प्रयोजनं यस्याः सा स्थानिनियमार्थः। स्थान्यन्तरव्यवच्छेदेन एकत्र प्रवर्तनं नियमः, स्थानिनियमः।
स्थान्यन्तरम् इत्युक्ते इकः इति षष्ठ्यन्तं पदं को अर्थः इकः स्थाने इत्यर्थः इकः एव स्थाने इति नियमनार्थः इक एव स्थाने गुणवृद्धिः भवतः अन्यस्मिन् स्थाने न इति स्थान्यन्तरम् इग्भिन्नः यः स्थाने भवति तत्र गुणवृद्धिः न प्रवर्तते इति वक्तुं स्थान्यन्तरव्यवच्छेदेन एकत्र प्रवर्तनम दूसरे स्थानियों को हटाकर इसी स्थानी के स्थान में आदेश हो एकत्रैव स्थाने आदेशः यथा स्यात् इति एतदेव प्रयोजनं स्थानिनि नियमः एव प्रयोजनं यस्य अर्थ शब्द का यहाँ पर प्रयोजन ये अर्थ है स्थान्यंतर व्यवच्छेदेन एकत्र प्रवर्तनम अर्थः प्रयोजनं यस्याः सा स्थाने नियमार्थः सो परिभाषा इयं स्थाने नियमार्थः अवगतं वा आम् अवगतम् इदं सूत्रं नाम परिभाषा कुत्र प्रवर्तते यत्र लिंगं किमपि भवति तत्रैव प्रवर्तते किमपि संकेतं किमपि स्यात् तत्रैव परिभाषा सूत्रं गच्छति लिंगवती परिभाषा इति उच्यते तस्य प्रवर्तनात् किं भवति यः अनियमः भवति स अनियमः वारितः सन् नियमेन विधेः प्रवृत्तिर्भवति विधिसूत्रं प्रवर्तते परन्तु विधिप्रवेशस्य प्रसंगे तावत् तत्र कश्चन अनियमः भवति स्थानिनः स्थानिनो अनियमं दृष्ट्वा इदं सूत्रं प्रवर्तते प्रवृत्तौ सति किं भवति स्थानिविषये नियमं करोति अत्रैव स्थाने गुणः भवेत् अस्मिन्नेव स्थाने वृद्धिर्भवेत् इति नियमं कृत्वा विधिसूत्रं सम्यक् सञ्चालयति इति परिभाषायाः फलमिदं पश्यामः अनियमप्रसङ्गे नियमो विधीयते इति वृत्तिः किमस्ति परिभाषा इयं स्थानिनियमार्थः अनियमप्रसङ्गे नियमो विधीयते इति अनियमप्रसङ्गे नियमो विधीयते इति तस्य व्याख्यानं तत्रैव न्यासे सर्वं लिखितमस्ति यत्र साक्षात् स्थानी न निर्दिष्टः सार्वधातुक आर्धधातुकयोः इति एकं सूत्रं वर्तते अष्टाध्यायी अस्ति वा सर्वेषाम् अष्टाध्यायी पुस्तकम् अस्ति खलु अस्ति सार्वधातुकयोः इति सूत्रं पश्यन्तु एकवारं कुत्र अस्ति सप्तमाध्यायस्य तृतीये पादे वर्तते 84 सार्वधातुक आर्धधातुकयोः इति सूत्रं चतुरशीतिः सार्वधातुक आर्धधातुकयोः इत्यत्र का विभक्तिः षष्ठी विभक्ति सप्तमी द्विवचनं सप्तमी द्विवचनं को अर्थः सप्तम्याः सार्वधातुक निर्दिष्टे पूर्वस्य खलु सार्वधातुके परतः पूर्वस्य आर्धधातुके परतः पूर्वस्य अत्र किं किम् अनुवर्तते सार्वधातुक आर्धधातुकयोः इत्यत्र गुणः इति अनुवर्तते वा आम् कुत्र अस्ति गुणः इति पदं 82 किं सूत्रं तत् किं सूत्रं मिदेर्गुणः मिदेर्गुणः इति सूत्रात् गुणः इति पदम् अनुवर्तते इदानीं सार्वधातुक आर्धधातुकयोः गुणः सार्वधातुके आर्धधातुके च परे गुणः भवति इति अवगतम् कस्य गुणः भवति कस्य स्थाने गुणः भवति एकं पदम् अनुवर्तते अङ्गस्य इति पदम्
षष्ठाध्यायस्य चतुर्थे पादे आदिमं सूत्रमिदम् षष्ठाध्यायस्य चतुर्थपादस्य आदिमं सूत्रम् अङ्गस्य 641 अङ्गस्य तत् सर्वम् अनुवर्तते कियत्पर्यन्तम् अभ्यासपर्यन्तम् अथवा सप्तमाध्याय समाप्तिपर्यन्तम् तत्र अङ्गस्य अनुवर्तते अङ्गस्य इति पदम् अनुवर्तते इदानीं सारधातुक अथवा आर्धधातुकयोः परयोः किं भवति अङ्गस्य गुणः भवति इति उक्तं सूत्रार्थः खलु इदानीम् अङ्गम् इति बहु विस्तृतं भवति अङ्गम् इत्युक्ते यद्यद् प्रत्ययोत्पादनसमर्थं भवति तत् सर्वम् अङ्गं भवति प्रत्ययोत्पादनक्षमः क्षमा या प्रकृतिर्भवति तस्याः प्रकृतेः अङ्गम् इति संज्ञा खलु यस्मात् प्रत्ययविधिः तदादि प्रत्ययेऽङ्गम् या प्रकृतिः प्रत्ययम् उत्पादयितुं समर्था भवति तस्मिन् प्रत्यये परे तस्याः प्रकृतेः अङ्गम् इति संज्ञा खलु इत्युक्ते सर्वेषां अथवा सर्वासां प्रकृतीनां सारधातुके अथवा आर्धातुके च परे गुणो भवति इति सूत्रार्थः जायते अङ्गस्य गुणो भवति इति खलु अङ्गस्य गुणो भवति इति सूत्रार्थः इदानीं सर्वत्र गुणस्य प्रसक्तिर्भवति यद्यदङ्गं भवति प्रत्ययोत्पादनसमर्थं यद्यदङ्गं भवति तस्य अङ्गस्य अथवा सार्वधातुकम् अथवा आर्धातुकं धातोः द्वे प्रत्यये विधीयते खलु सार्वधातुकं वा भवति अथवा आर्धातुकं वा भवति अन्यत् किमपि नास्ति धातोः द्वे प्रत्यये विधीयते अथवा सार्वधातुकम् अथवा आर्धधातुकं तिंशित् सार्वधातुकं भवति अन्यत् सर्वम् आर्धधातुकम् इति भवति इदानीं तस्मिन् अथवा सार्वधातुकम् अथवा आर्धधातुकं तस्मिन् परे किं भवति पूर्वं यदङ्गं भवति मुख्यतः धातुरूपम् अङ्गं भवति तेषां सर्वेषां किं भवति सर्वेषाम् अङ्गानां गुणप्रसक्तिर्भवति इष्टं वा नेष्टं तथा करणं न इष्यते सर्वत्र सर्वेषां धातूनां गुणविधानं नेष्टम् अतः अनियमः प्रसक्तः सर्वत्र गुणस्य प्राप्तिर्भवति नियमेन नास्ति सर्वत्र अङ्गस्य स्थाने गुणः अङ्गस्य स्थाने गुणः अङ्गस्य स्थाने गुणः इति कृत्वा सर्वेषाम् अङ्गानां गुणप्रसक्तिर्भवति अनियमः जातः इदानीं नियमनार्थम् इदं सूत्रं गच्छति इदं सूत्रं किं करोति पश्यति अत्र इदं योजयन्तु इदानीम् इकः इति गुणवृद्धि इति गुणवृद्धि इति एतत् सर्वं योजयन्तु अस्याः परिभाषा इयं परिभाषा या अस्ति सा कदा प्रवर्तते यत्र अनियमः भवति तत्र प्रवर्तते अत्र अनियमः अस्ति वा सार्वधातुकार्धधातुकयोः इत्यत्र अस्ति एव अस्ति सर्वत्र गुणस्य प्रसक्तिरस्ति इति अनियमः अतः अनियमं दृष्ट्वा इदं प्रवर्तते अस्य प्रवृत्तौ किमपि लिङ्गम् अपेक्षितम् एवमेवम् अस्ति चेत् अहं प्रविशामि इति वदति किं किम् अपेक्षितम् अस्याः परिभाषायाः प्रवृत्तौ किं किम् अपेक्षितं भवति गुणः इति गुणः वृद्धिः इति वृद्धिः गुणस्य विधानं भवति परन्तु कथं स्यात् गुणः इति उच्चार्य गुणः यत्र विधीयते तत्र इयं प्रवर्तते अत्र अस्ति वा तथा गुणशब्दम् उच्चार्य गुणस्य विधानं भवति वा भवति कुतः मिदेर्गुणः इति गुणस्य अनुवृत्तिः सार्वधातुकार्धधातुकयोः इत्यत्र अस्ति अत्र गुणस्य विधानम् अकारो भवति इति कृत्वा नास्ति गुणः भवति इति अस्ति वा क्वचित् सूत्रेषु किं किं भवति केवलस्य अकारस्य विधानं करोति केवलस्य एकारस्य विधानं करोति क्वचित् ओकारस्य विधानं करोति अयम् ओकारः गुणसंज्ञकः अस्ति वा न वा ओकारः गुणसंज्ञकः तद्भावितानाम् अतद्भावितानाम् इत्युक्तत्वात् खलु
ओकारः गुणः इति उच्चार्य ओकारं विधीयते चेदपि तथा न चेदपि उभयोरपि ओकारयोः गुणसंज्ञा अस्ति। कुतः? अस्माकं शास्त्रे तद्भावितानाम् अतद्भावितानाम् अकार एकार ओकाराणां गुणसंज्ञा अस्ति इति उक्तत्वात्। इदानीम् इदं सूत्रं किं वदति, परिभाषासूत्रं किं वदति, भवद्भिः ओकारस्य विधानं विधीयते, परन्तु ओकारं कथं विधीयते अथवा ओकारः कथं विधीयते? गुणः इति उच्चार्ये यदि विधीयते चेत् अकारः विधीयते भवतु, अकारः गुणो भवति इति कृत्वा अकारस्य विधानं यदि भवति, एकारस्य विधानं गुणो भवति इति कृत्वा एकारविधानम् इति चेदस्ति, तर्हि इदं सूत्रं प्रवर्तते। गुणः इति गुणः, गुणवृद्धि इति गुणवृद्धि इत्युक्ते गुणशब्दम् उच्चार्य गुणः, वृद्धिशब्दम् उच्चार्य वृद्धिः इत्यर्थः। अवगतं वा? इदानीं सार्वधातुकार्धधातुकयोः इत्यत्र अनियमः जातः, सर्वेषाम् अङ्गानां गुणो भवति इति गुणस्य प्रसक्तिः। तं दृष्ट्वा इदं सूत्रं प्रवर्तते, इको गुणवृद्धिः इति परिभाषासूत्रं गच्छति। पश्यति, किं पश्यति? अत्र अङ्गस्य स्थाने अनियमेन सर्वेषाम् अङ्गानां गुणस्य प्राप्तिर्भवति। अत्र गुणस्य प्राप्तिः गुणशब्दम् उच्चार्य विधीयते। गुणो भवति इति कृत्वा गुणः विधीयते, तर्हि मया अत्र प्रवेशः करणीयः इति कृत्वा इदं सूत्रं प्रवृत्तं भवति। किं करोति? इकः इति, इकः इति पदम् उपस्थापयति। इकः इति इत्युक्ते षष्ठ्यन्तस्य पदस्य उपस्थापनं करोति। इकः इति पदं, षष्ठ्यन्तं पदं, वेरी गुड, इकस् इति पदस्य उपस्थापनं करोति। इदानीं सूत्रे एकं शब्दं नूतनम् आगतं, सारधातुक आर्धधातुकयोः परयोः गुणः भवति कस्य? इकः अङ्गस्य इति। इकः अङ्गस्य, अति सुन्दरम्, अति इकः सुन्दरम्। अङ्गस्य इति एकं नूतनं पदम् अनेन सूत्रेण उपस्थापितं भवति। सार्वधातुक आर्धधातुकयोः परयोः गुणः भवति कस्य? अङ्गस्य। कीदृशस्य अङ्गस्य? इकः अङ्गस्य। इकः इति इदानीं विशेषणं, विशेषणं तदन्तस्य संज्ञा स्यात्, येन विधिः तदन्तस्य इति। तर्हि किं भवति? इगन्तस्य अङ्गस्य इति सूत्रार्थः भवति। इगन्तस्यैव अङ्गस्य गुणो भवति, नान्तस्य अङ्गस्य, अन्यस्य न अन्यान्तस्य अङ्गस्य इति। एवं च व्यञ्जनान्तस्य अङ्गस्य गुणो न भवति, आकारान्तस्य अङ्गस्य गुणो न भवति, ऐकारान्तस्य औकारान्तस्य ओकारान्तस्य सन्ध्यक्षराणाम् अङ्गानां गुणो न भवति। अवगतं वा? केवलं यद् इगन्तम् अङ्गं भवति तस्यैव गुणो भवति, नान्यस्य। इदं सूत्रं किं पश्यति? विधानं भवेत् कस्य? गुणस्य वा वृद्धेर्वा। कथं भवेत्? गुणशब्दम् उच्चार्य विधानं यदा भवति, वृद्धिशब्दम् उच्चार्य यत्र वृद्धेः विधानं भवति, तत्रैव इदं सूत्रं प्रवर्तते, नान्यत्र। इदमेव लिङ्गं, तदेव आदौ उक्तं। किमुक्तम्? अत्र पश्यन्तु, वृत्तिं पश्यन्तु। किमस्ति वृत्तिः? वृद्धिगुणौ स्वसंज्ञया शिष्यमाणौ, शिष्यमाणौ इत्युक्ते विधीयमानौ इत्यर्थः। यत्र वृद्धिः अथवा गुणः स्वसंज्ञाद्वारा यत्र विधीयेत, वृद्धेः विधानं भवेत्। कथं? वृद्धिशब्दम् उच्चार्य स्वसंज्ञया विधानं यत्र भवति तदा एव इकः एव स्थाने वेदितव्यो इति नियमं करोति। इकः एव स्थाने भवति वृद्धिः, इकः एव स्थाने गुणः भवति। यत्र नियमः नास्ति तत्र प्रवर्तते वा? न प्रवर्तते। पश्यामः। सिचिवृद्धिः परस्मैपदेषु, अत्रापि एवमेव स्थितिः। सिचिवृद्धिः परस्मैपदेषु, सूत्रं कुत्र अस्ति इदं? सिचिवृद्धिः परस्मैपदेषु सप्तमाध्यायस्य द्वितीयपादस्य आदिमं सूत्रं 7-1।
लब्धं वा? लब्धं लब्धं। को अर्थः अस्य? परस्मैपदेषु परतः सिच् तस्मिन् परे अङ्गस्य वृद्धिर्भवति इति सूत्रार्थः। परस्मैपदेषु इति सप्तमी, सिचि इत्यपि सप्तमी। लुङ्लकारविषये इदं सूत्रम्। परस्मैपदपरे सिचि परतः किं भवति? वृद्धिर्भवति। कस्य स्थाने वृद्धिर्भवति? अनुवर्तते अङ्गस्य इति। अङ्गस्य स्थाने वृद्धिर्भवति। सर्वस्य अङ्गस्य वृद्धिर्भवति वा? सर्वेषाम् अङ्गानां वृद्धिर्भवति वा इति चेत् इकः उपदिष्टते। इकः अङ्गस्य वृद्धिर्भवति। अर्थः इगन्तस्य अङ्गस्य वृद्धिर्भवति, अन्य अन्तस्य अङ्गस्य वृद्धिः नैव भवति। अनियमः जातः, सर्वेषाम् अङ्गानां वृद्धिर्भवति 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 इति। तं वारयितुम्, अनियमं वारयितुं नियमं करोति। अत्रैव भवतु वृद्धिः, अन्यत्र मास्तु इति। यत्र साक्षात् स्थानी न निर्दिष्टः, साक्षात् स्थाने न निर्दिष्टश्चेत्, यथा सारधातुकारधातुकयोः सिचि वृद्धिः परस्मैपदेषु इत्यादौ, तत्र अनियमे प्रसक्ते कस्य कस्य वृद्धिः कस्य कस्य न इति कश्चन नियमः नास्ति। अनियमे प्रसक्ते नियमम् एषा करोति, एषा परिभाषा नियमं करोति। किमिति? इकः एव नान्यस्य इति। इक एव स्थाने भवति वृद्धिः, इक एव स्थाने गुणो भवति इति नियमं करोति। अन्यस्य स्थाने न इति नियमस्य व्यावृत्तिः, नियमात् व्यावृत्तिः। अतः स एव अस्याः विषयो वेदितव्यः। अस्याः परिभाषायाः कः विषयः इति चेत् स एव वेदितव्यः, यत्र स्थानी न निर्दिष्टः, यत्र स्थानी न निर्दिष्टः स एव विषयः अस्य। यत्र स्थानी निर्दिश्यते तर्हि तत्र न भवति। अतः स एव अस्याः विषयो वेदितव्यः, न तु यत्र साक्षात् स्थानी निर्दिश्यते सो अपि। उदाहरणार्थम् ओर्गुणः अत उपधायाः इति। इदानीम् अत उपधायाः इति एकं सूत्रमस्ति। कुत्र अस्ति? सप्तमाध्यायस्य द्वितीयपादस्य अन्ते वर्तते। मृजे वृद्धिः अचोइनिति अत उपधायाः तद्धितेष्वचामादेः किति च। 7 to अन्ते लास्ट् मध्ये अस्ति। पश्यन्तु, अस्ति वा? लब्धं वा? 116 7 to 116 किम् अनुवर्तते? किम् अनुवर्तते? मृजेः वृद्धिः इति सूत्रात् वृद्धिः इति पदम् अनुवर्तते। अचोइनिति इति सूत्रं वर्तते। अस्ति वा? अचोइनिति इति सूत्रमस्ति वा तत्र? महोदय, आम् महोदय। इनिति इति अनुवर्तते सप्तमी। अत उपधायाः इति इदं सूत्रम्। अतः इत्यस्य को अर्थः? अकारस्य स्थाने इत्यर्थः। उपधायाः इति षष्ठी विभक्तिः। उपधारूपस्य अकारस्य स्थाने इत्यर्थः, विशेषणं तस्य। अतः इत्यस्य विशेषणम्। उपधायाः अकारस्य स्थाने वृद्धिर्भवति। कदा? णित् प्रत्यये परतः अथवा णित् प्रत्यये परतः, अथवा णित् चवर्गपञ्चमः इत् स्यात्, अथवा टवर्गपञ्चमः ट नकारः इत् स्यात्, अथवा चवर्गपञ्चमः ञकारः इत् स्यात्। णिति प्रत्यये परतः किं भवति? उपधाभूतस्य अकारस्य वृद्धिर्भवति इति उच्यते। उदाहरणं किं वक्तुं शक्यते वा? भागः इति एकम् उदाहरणं वर्तते। पठ पाठयति इति अपि भवति। पाकः, पाकः पाठयति इति मास्तु, पाकः। पाकः श्रुतं वा? पाकः पच इति धातुः कः प्रत्ययः? गञ् प्रत्ययः। घञ् प्रत्ययः। यत् पच्यते स पाकः इति कर्मणि घञ् प्रत्ययः क्रियते। घञ् प्रत्ययः इत् अस्ति वा? आम्, इत् अस्ति। इदानीं
ईत् अस्ति इति कारणेन अकारः घञ् प्रत्यये किम् अवशिष्यते? घकारः लशक्पतद्धिते इत्यनेन गच्छति, ञकारः हलन्त्यम् इति गच्छति, एवं च अ इति अवशिष्यते। अस्मिन् अकारे ङिति प्रत्यये परतः पच् इति धातुः, पच् इति धातुः तदेव अङ्गं च खलु? एतत् अङ्गं च अस्ति। अस्य अङ्गे उपधा का अत्र? पच् इत्यत्र उपधा अकारः। अकारः उपधायां वर्तते। अस्य उपधाभूतस्य अकारस्य किं भवति? ङिति प्रत्यये परतः वृद्धिर्भवति। इदानीं स्थाने निर्दिष्टः अस्ति वा नास्ति वा? अत्र कस्य स्थाने वृद्धिर्भवति इति निर्देशः अस्ति वा नास्ति वा? अस्ति वा? अस्ति, अस्ति एव। अस्ति एव। अतः इदं सूत्रं न गच्छति। यत्र स्थानी निर्दिश्यते तत्र इदं सूत्रम् इको गुणवृद्धि इति सूत्रं न गच्छति। यत्र स्थानी न निर्दिश्यते तत्रैव इयं परिभाषा गच्छति। अत्र अतः उपधायाः इति साक्षात् स्थाने निर्दिश्यते। अकारस्य एव कीदृशस्य अकारस्य? उपधाभूतस्य अकारस्य भवति इति सर्वं निर्दिष्टं वर्तते अत्र। अतः इदं सूत्रं न गच्छति। अत्र किं किम् अस्ति? वृद्धिर्भवति इति वृद्धिसंज्ञाद्वारा एव विधीयते वृद्धिः, तथा अपि स्थानिनिर्देशोऽपि अस्ति इति कारणेन इदं सूत्रं न प्रवर्तते, परिभाषासूत्रम्। अवगतं वा? अवगतम्। तत्र कण्डीशन् द्वयम् अपेक्षितं। किं किम्? एकः तावत् स्थानिविषये नियमः न स्यात्, स्थानिनो निर्देशः न स्यात्, स्पष्टतया स्थानिनिर्देशः न स्यात्। स्थानिनिर्देशः सर्वथा नास्ति इति नास्ति, किमपि अस्पष्टं स्थानिनिर्देशः, किमपि अस्पष्टः तावत् स्थानिनिर्देशः क्रियते। अङ्गस्य वृद्धिः, अङ्गस्य गुणः इति। स्थानिनिर्देशे अस्पष्टता स्यात् इति आदिमं कण्डीशन्। द्वितीयं कण्डीशन् किमस्ति? गुणशब्दद्वारा गुणस्य विधानं, वृद्धिशब्दद्वारा वृद्धेः विधानम् इति द्वितीयं कण्डीशन्। एतद् उभयं यत्र वर्तते तदा इयं परिभाषा गच्छति। अवगतं वा? अवगतम्। यत्र गुणवृद्धिशब्दाभ्यां गुणवृद्धिः विधीयेते तत्र इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अवगतं वा? अनियमप्रसङ्गे नियमः विधीयते इति। इदमेव परिभाषा प्रवृत्तौ कारणं वदति इदानीं। कुत्र कुत्र प्रवर्तते इयं परिभाषा? वृद्धिगुणौ स्वसंज्ञया शिष्यमाणौ इक एव स्थाने वेदितव्यौ इति। परिभाषायाः प्रवृत्तौ किं किं लिङ्गं, किं किम् अपेक्षितम् इति चेत् लिङ्गवती परिभाषा इति उच्यते। यत्र लिङ्गं तत्र उपतिष्ठते। वृत्तिकारः तन् लिङ्गं दर्शयति। इदानीं वृत्तिकारः, काशिकावृत्तिकारः तं लिङ्गं दर्शयति। किं लिङ्गम् इदं? वृद्धिगुणौ इति। तत्र वाक्यं पश्यन्तु। वृद्धिगुणौ स्वसंज्ञया शिष्यमाणौ इक एव स्थाने वेदितव्यौ इति अस्ति वा उपरि? वृद्धिगुणौ स्वसंज्ञया शिष्यमाणौ इक एव स्थाने वेदितव्यौ इति वृद्धिः। तत्र वृद्धिगुणौ इति आरभ्य तं लिङ्गं दर्शयति। किं? यत्र वृद्धिः इति या वृद्धिः, यत्र वृद्धिः इति या वृद्धिः, गुणः इति यो गुणः। इति शब्दस्य महिम्ना किं भवति? इति शब्दस्य यत्र यत्र उच्चारणं भवति तर्हि इति शब्दः किं करोति? शब्द अर्थयोः यः अभेदः वर्तते तम् अभेदं विघटयति, विद्यते। अर्थः शब्दः इति भिन्नौ पदार्थौ एकं न इति वदति। इदानीम् इति शब्दस्य महिम्ना किं भवति? शब्दार्थयोर्मध्ये यः अभेदः आसीत् स अभेदः इदानीं विघटीभवति, विच्छिद्यते। इदानीं विच्छेदेन गुणः इति यो गुणः इत्यस्य को अर्थः? गुणशब्द इति उच्चार्य यत्र गुणः इत्यर्थः। गुण ऐसा जो गुण,
वृद्धि ऐसा जो वृद्धि अथवा ऐसी जो वृद्धि। को अर्थः वृद्धिशब्दः यत्र भवति, गुणशब्दः यत्र भवति, तत्र यदि गुणस्य विधानं वा वृद्धेर्विधानं वा भवति, तत्र इयं परिभाषा प्रवर्तते इति लिङ्गं प्रदर्शितं। किम्? एकं लिङ्गं तावत् यत्र गुणवृद्धिशब्दमुच्चार्य विधानं भवति तत्र एव गच्छति इति। अवगतं वा? लिङ्गं नाम अत्र लक्षणं वा सूचनं वा? लक्षणं सूचनं। अस्य प्रवृत्तौ किमपि सूचना अपेक्षिता भवति। इदं तत्र प्रवर्तते इत्यस्य अन्यत्र अधिकारसूत्रस्य कृते स्वरितत्वं लिङ्गं, स्वरितत्वमस्ति इति कारणेन अधिक्रियते। परिभाषा प्रवृत्तौ किमपि अपेक्षा वर्तते, नो चेत् विधिसूत्रे एवमेव न गच्छति। जब तक बुलावा ना हो तब तक प्रवेश नहीं करना चाहिए, है ना? यहाँ पर बुलावा कैसे मिलती है? तो उसको संकेत कर देते हैं कि हम जो है गुण या वृद्धि शब्द के उच्चारण करते हुए अगर हम वृद्धि अथवा गुण का विधान करते हो तो ये उसका संकेत है, बुलावा समझ लीजिए। तो ये और जहाँ स्पष्टता निर्देश नहीं है वहां भी नहीं आएगा। है, ये दो संकेत है। अच्छा, ये दो संकेत दोनों होनी चाहिए वहां पर। वहां प्रधान क्या है? गुण वृद्धि का शब्दों का उच्चारण। गुण वृद्धि शब्दों का उच्चारण जो है वो प्रधान संकेत है। अच्छा, हाँ, और अनियम जो है ये दूसरा संकेत है। शिष्यमाणौ नाम किम्? विधीयमानौ। अस्तु। स्वसंज्ञया विधीयमानौ। वृद्धिगुणौ स्वसंज्ञया यत्र विधीयेते, शिष्यमाणौ इत्यस्य विधीयेते इत्यर्थः। तत्र इकः एव, इकः एव स्थाने भवति। भवतः गुणवृद्धि इकः एव स्थाने भवतः इति तस्मिन्नेव स्थाने वेदितव्यो इति अर्थः भवति। अवगतं वा? अवगतं महोदय। तद्यथा त्यदादीनामः इति एकं सूत्रं वर्तते। त्यदादीनाम् अङ्गानां किं भवति? विभक्तौ परतः अकारादेशो भवति इति सूत्रार्थः। श्रुतं स्यात् इदं सूत्रं, पूर्वमपि भवद्भिः अधीतमेव स्यात्। त्यदादीनामः कुत्र अस्ति इदं सूत्रं? सप्तमाध्यायस्य द्वितीये पादे वर्तते। पश्यन्तु तत्र 7 to प्रायेण 80तमं वा 80 सूत्रादूर्ध्वं वा किमपि अस्ति। पश्यन्तु। Oh, 7 to 102. 102। तत्र विभक्तौ इति वर्तते। अष्टन आविभक्तौ इति सूत्रम् अस्ति वा तत्र? अस्ति। विभक्तौ इति अधिकारः वर्तते। विभक्तौ इति अधिकारः। विभक्तौ परतः त्यदादीनाम् अह इति सूत्रम्। विभक्तौ परतः त्यदादीनाम् अङ्गानां किं भवति? अकारादेशः अह इत्यर्थः। इदानीम् अकारः गुणसंज्ञकः अस्ति वा न वा? गुणसंज्ञकः अस्ति एव, परन्तु गुणरूपः अकारः इति उच्चार्य विधीयते वा? त्यदादीनां गुणः इति अकारस्य विधानं भवति वा, अथवा अ इति साक्षात् अकारस्य विधानं भवति वा? साक्षात् अकारस्य। इदानीं गुणसंज्ञया विधीयते वा अथवा केवलः अकारः विधीयते वा? अकारः। संज्ञया विधानं नास्ति अत्र खलु। त्यदादीनाम् अङ्गानां गुणसंज्ञया गुणसंज्ञारूप अकारस्य विधानम् अस्ति वा इति चेत् नास्ति। तर्हि साक्षात् अकारस्य विधानं वर्तते। अयम् अकारः यद्यपि गुणसंज्ञकः, परन्तु गुणः इति संज्ञाम् उच्चार्य, संज्ञापदम् उच्चार्य गुणस्य विधानं नास्ति अत्र। अतः इदं सूत्रं न प्रवर्तते। नो चेत् किं स्यात्? त्यदादीनाम् अङ्गानाम् इकः स्थाने अकारादेशो भवति इति स्यात्। तर्हि त्यदादिशब्दाः बहवः सन्ति। त्यदादयः, त्यद्, इदम् इत्यादि सर्वं। तत्र इदमादीनाम् इकारस्य स्थाने भवति, त्यदादीनां त्यत् इति तकारस्य स्थाने अकारादेशः नैव स्यात्। त्यदादीनां मध्ये
यद्यद् इगन्तमस्ति तेषामेव भवति, अथवा इग्वर्णाः यत्र भवन्ति तेषामेव अकारादेशः भवति, नान्यस्य इति नियमः स्यात्। अतः उच्यते अत्र अकारः यद्यपि गुणसंज्ञकः, परन्तु गुणः इति कृत्वा अत्र अकारस्य विधानं नास्ति, केवलं साक्षात् अत्र तु साक्षादेव अकारस्य विधानं, स्वसंज्ञया विधानं नास्ति। अतः लिङ्गं नास्ति इति कारणेन इयं परिभाषा न प्रवर्तते। यथा त्यदादीनामः इत्यत्र अकारः त्यदादीनाम् इकः स्थाने न भवति। अवगतं वा? वृद्धिगुणौ आम् वृद्धिगुणौ आम्, आम्। स्वसंज्ञया शिष्यमाणौ इक एव स्थाने वेदितव्यौ। This is the example of first lakshana, right? Tadadinam. त्यदादीनामः अत्र तु न्यासकारेण अनियमः यत्र भवति तत्रैव गच्छति इति एकं तु सूचितमेव तेन। स्थानीयनिर्देशः यदि चेदस्ति, साक्षात् स्थानीयनिर्देशः अस्ति चेत् तत्र इदं सूत्रं न प्रवर्तते। यत्र स्थानीयनिर्देशः नास्ति, गुणवृद्धिशब्दाभ्यामपि गुणवृद्धिः न विधीयते अत्र। इदानीं त्यदादीनाम् इत्युक्तं, त्यदादीनां कस्य स्थाने भवति कस्य स्थाने न भवति इति स्थानीयनिर्देशे अनियमः इदानीमपि अस्ति, अस्ति वा? त्यदादीनाम् इत्युक्तं, त्यदादीनां कस्य स्थाने, अन्त्यस्य स्थाने वा, आदेः वा, मध्यस्य वा, किमपि नोक्तं। स्थानीयनियमः अत्रापि नास्ति, परन्तु अत्र गुण इति उच्चार्य गुणस्य विधानं नास्ति इति कारणेन इदं न प्रवर्तते। इदं तावत् प्रथमम् आदिमं कण्डीशन्, तत् प्रबलं कण्डीशन्। इदं प्रथममेव न, इदं प्रबलं। प्रबलं किमस्ति? गुणशब्दम् उच्चार्य गुणस्य विधानं, वृद्धिशब्दम् उच्चार्य वृद्धेर्विधानं यदि भवति तदा एव प्रवर्तते। तत्रापि गच्छति, पश्यति च किम् इति, अत्र स्थानिनियमः अस्ति वा न वा इति। स्थानिनि अनियमः अस्ति इति यदि पश्यति चेत् तर्हि प्रविशति, नो चेत् तत्रापि न प्रविशति। इदानीं परिभाषायाः स्वरूपं किं किम् एतदुभयम् अस्माभिः इदानीम् अधीतं। किं किं लिङ्गवती परिभाषा, यत्र यत्र लिङ्गं तत्र तत्र उपस्थितं भवति परिभाषासूत्रं। तद्यथा एवमेव यथा अत्र इको गुणवृद्धिः इत्यत्र गुणवृद्धिशब्दोच्चारणं कृत्वा यत्र गुणस्य विधानं वृद्धेर्विधानं भवति तद् लिङ्गम्। एवमेव षष्ठीस्थाने योग इत्यस्य किं लिङ्गम्? षष्ठीस्थाने योग इति परिभाषासूत्रं। कुत्र गच्छति तत्सूत्रं षष्ठीस्थाने योग? यत्र षष्ठ्यन्त सूत्रे षष्ठी भवति तत्र इदं सूत्रं गच्छति। तत्रापि किं, तत्रापि कुत्र गच्छति? यत्र तस्याः षष्ठेः काचित् सम्बन्धविशेषः अनिर्धारितो भवति चेत्, अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्या। षष्ठेः कः अर्थः? षष्ठीविभक्तेः कः अर्थः? सम्बन्धो अर्थः, सम्बन्धः। उदाहरणार्थं दशरथस्य रामः, दशरथस्य रामः, को अर्थः अत्र दशरथस्य इत्यस्य? सम्बन्धः, पुत्र इति सम्बन्धः। दशरथस्य पुत्रः इत्यर्थः। दशरथस्य पुत्रः रामः, अयं दशरथस्य रामः इत्यस्य को अर्थः? दशरथः पिता, रामः पुत्रः। एवं पुत्रः जनकः इति जन्यजनकभावः सम्बन्धः इति तत्र षष्ठेः अर्थः। षष्ठेः कियत् अर्थाः सन्ति? बहवः सन्ति। अस्तु, 100 षष्ट्यर्थाः ततोपि। अरे बापरे। 100 अर्थाः उक्ताः, 100 अर्थाः उक्ताः। ततोपि यदि अधिकं दृश्यते चेत् ते अपि भवितुं शक्यन्ते। एवं वा? एवं। उदाहरणार्थं मम पुस्तकम् इति उच्यते। मम पुस्तकम् इत्यस्य को अर्थः? अहं तस्य स्वामी, अहं तस्य स्वामी अस्मि, तत् पुस्तकं मम स्व अस्ति इति स्वस्वामिभावः सम्बन्धः। मम पुस्तकम् इत्यत्र मम इत्यत्र षष्ठीविभक्तेः अर्थः।
एवं यावन्तः अर्थाः सन्ति षष्ठीविभक्तेः तत्सर्वं पर्यालोच्य एकमपि अर्थम् अत्र न सङ्गच्छते इति यदा भवति तदा इयं परिभाषा गच्छति षष्ठिः स्थाने योगः इति करोति। अवगतं वा? लोके ये ये अर्थाः षष्ठीविभक्तेः प्रसिद्धाः सन्ति ते सर्वे अपि यत्र यदा न सङ्गच्छन्ते तदा षष्ठीस्थाने योगः गच्छति। इदानीम् एकम् उदाहरणं वदन्तु। सार्वधातक आर्धातकयोः गुणः इति वदति। सार्वधातक आर्धातकयोः परयोः अङ्गस्य गुणः। अङ्गस्य इत्यत्र षष्ठी अस्ति, अस्ति वा? अङ्गस्य इति षष्ठी अस्ति। अस्याः षष्ठेः कः अर्थः? लोके षष्ठेः बहवः अर्थाः दृष्टाः। जन्यजनकभावः, अवयव अवयवीभावः, स्वस्वामिभावः एवम्। एतत् सर्वमत्र सङ्गच्छते वा? तेषु सर्वेषु एकमपि वा सङ्गच्छते वा? अङ्गस्य अङ्गः अङ्गं पिता गुणः पुत्रः एवं कर्तुं शक्यते वा? जन्यजनकभावसम्बन्धः वक्तुं शक्यते वा? अवयव अवयवीभावसम्बन्धः अङ्गावयवः गुणः इति वक्तुं शक्यते वा? अङ्गः स्वामी गुणः स्व भवति एवं स्वस्वामिभावः सम्बन्धः इति वक्तुं शक्यते वा? न कोऽपि अर्थः तत्र सङ्गच्छते। यावन्तः षष्ठ्याः अर्थाः सन्ति तेषां सर्वेषाम् अप्रवृत्तिर्भवति। प्रवृत्तौ अपि षष्ठीविभक्तिः उपयुक्ता वर्तते। अनिर्धारितसम्बन्धविशेषा षष्ठी। इदानीं निर्धारणं नास्ति कः इति कन्क्लूड् कर्तुं न शक्यते। अनिर्धारितसम्बन्धविशेषा षष्ठी। इदानीं स्थाने योगः बोध्या इति इदं सूत्रं गच्छति। अवगतं वा? पुस्तकस्य निर्माणं तस्य अर्थः अङ्गस्य गुणः अर्थमिव भवति कदाचित्। कथं पुनः? पुस्तकस्य निर्माणं। पुस्तकस्य निर्माणम् अत्र षष्ठेः कः अर्थः? अङ्गस्य गुणः। अङ्गस्य गुणः। पुस्तकस्य निर्माणं अङ्गस्य गुणः। समानो अर्थो वा? अहं मन्ये, न जानामि, न सम्यक् जानामि। नास्ति। पुस्तकस्य निर्माणम् इत्यत्र किमस्ति? निर्मितिभावः सम्बन्धः। अत्र गुणः भवति, गुणभावः सम्बन्धः। गुणः निर्मीयते वा? गुणस्य नूतनतया आविष्कारः क्रियते वा? गुणः क्रिया एव अस्ति। सर्वत्र तथा भवति। तर्हि गुणस्य आविष्कारः नास्ति, नाम गुणस्य प्रादुर्भावः अथवा पुस्तकस्य निर्मितिः इत्यस्य को अर्थः? यत्र अनिष्पन्नः कश्चन वस्तुः इदानीं निष्पद्यते इत्यर्थः। पुस्तकस्य निर्माणम् अथवा गृहस्य निर्माणं। पूर्वं गृहं नासीत्, इदानीं गृहस्य निर्मितिः क्रियते इत्युक्ते आविष्क्रियते अथवा सम्पद्यते इत्यर्थः। इदानीं यद्वस्तु नासीत् तस्य वस्तुनः निष्पत्तिः क्रियते। एवं च तथा किमपि अत्र नास्ति। निष्पत्तिः नास्ति अत्र। नाम अङ्गस्य गुणरूपेण निष्पत्तिः भवति वा? अङ्गस्य गुणः इत्यत्र अङ्गस्य गुणः इत्यस्य को अर्थः? अङ्गस्य गुणरूपेण निष्पत्तिः इति अर्थो वा? गुणरूपेण निष्पत्तिः नास्ति। अङ्गे अङ्गस्य स्थाने गुणः स्यात्, अङ्गस्य स्थाने गुणः आदिष्टो भवति। तत्र इयं परिभाषा प्रवर्तते। यत्र यत्र षष्ठीविभक्तेः यः अर्थः न निर्धारितो भवति तत्र इदं सूत्रं प्रवर्तते, षष्ठी स्थाने योगः। एवमेव सप्तमी विभक्तेरपि तस्मिन्निति निर्दिष्टे पूर्वस्य। तस्मिन्निति इत्युक्ते सप्तमी इत्यर्थः। सप्तमी विभक्तिः लिङ्गं। यत्र यत्र सप्तमी श्रूयते तत्र तत्र सर्वत्र निर्दिष्टे पूर्वस्य इति गच्छति। तस्मादिति उत्तरस्य। तस्मात् इति पदं। तस्मात् इति पञ्चम्यन्तं पदम्।
तस्मादिति पञ्चम्यन्तं पदं पञ्चमी विभक्तेः श्रवणात् तस्मादिति उत्तरस्य इति परिभाषा उपतिष्ठति। इदं लिङ्गम्। अवगतं वा? तेषां कृते षष्ठी विभक्तिः षष्ठी स्थाने योग इति सूत्रस्य लिङ्गम्, सप्तमी विभक्तिः तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्य लिङ्गम्, तस्मादित्युत्तरस्य इत्यत्र पञ्चमी विभक्तिः लिङ्गम्। एवम् अस्य सूत्रस्य किं लिङ्गम्? गुणः वृद्धिः। एवं यत्र यत्र गुणवृद्धिशब्दाभ्यां तयोः विधानं भवति तत्र तत्र उपस्थितम् इदं भवति इको गुणवृद्धिः। अवगतं वा? शनैः शनैः। एवं च इदानीं पश्यन्तु किं किं कृतम् इदं सूत्रं। सिचिवृद्धिः परस्मैपदेषु इत्यत्र दृष्टं किं परस्मैपदपरे सिच् अस्ति, तस्मिन् परतः अङ्गं, कीदृशम् अङ्गं? सर्वेषाम् अङ्गं, सर्वेषाम् अथवा सर्वेषाम् अङ्गानां वृद्धिर्भवति वा इति चेत् इको गुणवृद्धिः इति परिभाषायाः संसारात् इकः इति षष्ट्यन्तं पदम् उपस्थापयति। इकः अङ्गस्य इति करोति। विशेषविशेषणभावसम्बन्धः भवति, इगन्तस्य अङ्गस्य वृद्धिर्भवति इति सूत्रार्थः सिद्ध्यति। नियमः कीदृशः? अनियमः कीदृशः? कस्य अङ्गस्य भवति इति कोऽपि नियमः नासीत्। अनियमं दृष्ट्वा परस्मैपदपरे सिचिपरे वृद्धिर्भवति इति वृद्धिशब्दद्वारा वृद्धेः विधानमपि दृष्ट्वा इदं सूत्रं प्रवृत्तं भवति। वृद्धिशब्दम् उच्चार्य वृद्धिर्विधानम् अनियमः अपि अस्ति। कस्य स्थाने वृद्धिः इति इदानीं मया इकः इति षष्ठ्यन्तं पदम् उपस्थापनीयम् इति कृत्वा इदं सूत्रं गच्छति। इकः इति षष्ठ्यन्तं पदम् उपस्थापयति। अत्र स्थानीकः इति अनियमः, स्थानिनि अनियमं दृष्ट्वा इको गुणवृद्धिः इति सूत्रं प्रवर्तते। प्रवृत्तो सति किं भवति? इको गुणवृद्धिः इति परिभाषायाः संसारात् इकः इति षष्ठ्यन्तस्य पदस्य उपस्थापनेन इकः अङ्गस्य इति इदानीं स्थानी सम्यक् निर्दिष्टो भवति। कीदृशस्य अङ्गस्य? इगन्तस्य अङ्गस्य वृद्धिर्भवति इति, अन्यस्य अङ्गस्य वृद्धिः न भवति इति सर्वमिष्टं सिद्धं भवति। अवगतं वा? अवगतम्। कुत्र कुत्र प्रवृत्तं भवति इति सूत्रकारः वृत्तिकारः वर्णयति। किं वक्षति? सारधातुक आर्धधातुकयोः अङ्गस्य गुणः इति स इक एव स्थाने वेदितव्यः, तरति नयति भवति इति। एतावत्पर्यन्तं यद्यदुक्तं तदेव सर्वमस्ति तत्र। वक्षति सारधातुक आर्धधातुकयोः इति सूत्रं, तत्र अङ्गस्य इति एव अस्ति। तत्र किं? तत्र षष्ठ्यन्तं पदं किम् अस्ति? अङ्गस्य इत्येव अस्ति खलु। अधिकारबलात् अङ्गस्य इति पदम् अनुवर्तते सारधातुक आर्धधातुकयोः इत्यत्र। गुणः इत्यपि पदम् अनुवर्तते। सारधातुक आर्धधातुकयोः इति सप्तम्यन्तं पदं वर्तते एव। नाम सप्तमी विभक्तौ द्विवचनान्तं पदं तु अस्ति एव। सारधातुके परतः अथवा आर्धधातुके च परतः अङ्गस्य गुणः इत्येव अर्थः सूत्रस्य। अरे सर्वस्य अङ्गस्य भवति वा? अङ्ग इत्युक्ते तस्य महान् तत् क्षेत्रं तावत् बृहदस्ति, तस्मिन् सर्वत्र गुणस्य प्रसक्तिर्भवति वा इति चेत् अनियमं दृष्ट्वा इदं सूत्रं प्रवर्तते। तत्र सः इकः एव स्थाने वेदितव्यः। तेन तरति नयति भवति, तत्रैव भवति। तृ धातुः तरति, इगन्तमङ्गं तरति, नी नये नयति, भू सत्तायां भू ऊकारान्तं इगन्तमङ्गं भवति, गुणो भवति। अवगतं वा? अङ्गस्य सारधातुके अथवा आर्धधातुके गुणः इति सूत्रं, सारधातुक आर्धधातुकयोः इति। कीदृशस्य अङ्गस्य इति क्वश्चन् वर्तते सर्वेषां वा? परिभाषायाः संसारेण इकः इति पदम् उपस्थितं भवति। तेन इकः अङ्गस्य नान्यस्य गुणः सारधातुके आर्धधातुके वा परे इति सूत्रार्थः सिद्ध्यति। वृद्धिविषयेपि एवमेव अस्ति। वृद्धिः खल्वपि अकार्षीत् अहार्षीत् अचैषीत् अनैषीत् अलावीत् अस्तावीत् इति।
यदुक्तं तत्र अकार्षीत् इति रूपं साधयति अत्र। अकार्षीत् कः धातुः अत्र? डुक्रीकरणे डुक्रीकरणे। डुक्रीकरणे कोऽयं लकारः? लुङ् लकारः। लुङ् लकारः। रूपं किं किं भवति? अकार्षीत् अकार्षीत् अकार्षित् अकार्षीत् अकार्ष्टाम् अकार्ष्टाम् अकार्षुः अकार्षीः अकार्षीः अकार्षिष्टम् अकार्षिष्टम् न अकार्षीः अकार्ष्टम् अकार्ष्ट अकार्षम् अकार्ष्व अकार्ष्म अकार्ष्व वा? अकार्ष्व अकार्षम् अकार्ष्व अकार्ष्म। तो एवं अकार्षीत् इति कथं भवति? अकार्षीत् अकार्षीः अकार्षम् इति प्रथमपुरुषस्य एकवचनं, द्वितीयपुरुषस्य एकवचनं, उत्तमपुरुषस्य च एकवचनं। प्रथममध्यम उत्तमानां यद् एकवचनं भवति तत्र सर्वत्र वृद्धिप्रसक्तिः दृश्यते। एवमेव वा? किं किम् अस्ति अत्र? न, सर्वत्र एव वृद्धिः अस्ति। अकार्षीत् अकार्ष्टाम् अकार्षु सर्वत्र वृद्धिर्भवति। प्रथमा एकवचनमेव सर्वत्र अस्ति वृद्धिः। अकार्षीत् अकार्ष्टाम् अकार्षु सर्वत्र वृद्धिर्भवति। तत्र किं किम् अस्ति? सिचवृद्धिः परस्मैपदेषु इति सूत्रम्। अत्र किं किं कृतं? कृ धातुः तिप् प्रत्ययः लुङ्लकारस्य प्रथमपुरुष एकवचने, तत्र च्लिलुङि च्लेः सिच् इति सिच् प्रत्ययः। अडागमश्च क्रियते, स्टेप् 2 मध्ये अडागमः क्रियते। अट् कृ स् त् इति अस्ति। तिप् इति इकारस्य लोपः, तिपो इकारस्य लोपः इतश्च इति सूत्रेण गच्छति। तदनन्तरम् अ कृ अस्ति सिचो प्रत्यय इति सूत्रं। को अर्थः अस्य? सिच् परस्य सिच् ईटागम प्रत्येको ईडागमो भवति। ईडागमो भवति। ईडागमः कस्य भवति? अपृक्तसंज्ञकस्य सार्वधातुकस्य अपृक्तसंज्ञकस्य सार्वधातुकस्य ईडागमः भवति। कदा भवति? अस् धातोः उत्तरस्य अथवा सिचः उत्तरस्य। सिचः उत्तरस्य अस्ति सिचः इति पञ्चमी। अस्ति सिचः उत्तरस्य अपृक्तसंज्ञकस्य सार्वधातुकस्य ईडागमो भवति। तत्र अपृक्ते इति सप्तमी, तथापि तत् षष्ठ्यन्ततया विपरिणम्यते। कुतः? अस्ति सिचः इति पञ्चमी अस्ति इति कारणेन। ये जो लास्ट पॉइंट क्या बताया? अस्ति सिचो पंचमी, अपृक्ते सप्तमी में। तो ये दोनों जो हैं, अस्ति सिचः में पंचमी विभक्ति है, अपृक्ते में सप्तमी है। तो सप्तमी के पर रहते पूर्व को षष्ठ्यंत में परिवर्तित करना है, या पंचमी को बलवती मानकर सप्तमी को षष्ठ्यंत में परिवर्तित करना हो? क्या करें हम? तो हम पंचमी को बलवती मानकर सप्तमी अंत जो पद है उसको अप्रत्यय को अप्रक्तस्य कर देते। उभय निर्देशे पंचमी निर्देशो बलीयान। पंचमी निर्देशो बलीयान। तो इस कारण से सिच से उत्तर, सिचः उत्तरस्य अपृक्त संज्ञकस्य सार्वधातुकस्य ईडागमो भवति इति सूत्रम्। एवं च ईडागमः कस्य भवति? अपृक्त संज्ञकस्य सार्वधातुकस्य। सार्वधातुकं किम् अत्र? तिप् इति तकारः। इदानीम् इकारलोपे जाते इदानीम् अपृक्तसंज्ञकोऽपि अस्ति। अपृक्तः इत्युक्ते को अर्थः? एकाल् प्रत्ययः। यः प्रत्ययः एकाल् भवति, एक एव अल् भवति, एकाल् रूपस्य प्रत्ययस्य अपृक्तम् इति संज्ञा। इदानीं प्रत्ययोऽपि अस्ति, एकाल् रूपः अपि अस्ति, तस्य अपृक्तम् इति संज्ञा अस्ति। तकारस्य ईडागमः तस्य आदौ भवति। ईत् इति
अकृ सु ईत् इति। इदानीम् ईत् इति परस्मैपदम् अस्ति वा? ईत् इति आगमः तद्गुणीभूतः भवति, यस्य आगमः भवति तस्य अवयवः भूतः भवति। इदानीम् ईत् इति परस्मैपदम्, परस्मैपदपरे सिज् अस्ति वा? अस्ति। अस्ति। तस्मिन् परे अङ्गमस्ति वा? अस्ति। अङ्गं किम्? अकारादारभ्य कृ इति ऋकारपर्यन्तम्। अकृ अकृ इति सर्वम् अङ्गम्। इदानीं कीदृशम् अङ्गमिदम्? इगन्तम् अङ्गम्। इगन्तम् अङ्गम्। इदानीं परस्मैपदपरे सिचि परतः अङ्गस्य वृद्धिर्भवति इत्युक्तम्। इदानीम् अङ्गस्य कस्य इति चेत् इगन्तस्यैव भवेतु, नान्यस्य। यदि कृ इति इगन्तमङ्गं न स्यात् तर्हि तत्र वृद्धिर्न भवति। इदानीं वृद्धिः भवति कुतः? इदम् इगन्तमङ्गम् अस्ति इति कारणे। अत्र सिचिवृद्धिः परस्मैपदेषु इति अङ्गस्य वृद्धिः प्राप्नोति। अत्र वृद्धिः कथमस्ति? वृद्धिशब्दम् उच्चार्य वृद्धिर्विधीयते, अतः इक् परिभाषा उपतिष्ठते। इकः इति षष्ठ्यन्त परस्मैपदपरे सिचि परतः इगन्तस्य अङ्गस्य वृद्धिर्भवति। एवं च कृ धातुः इदानीं वृद्धिमापद्यते, वृद्धिं सम्पद्यते। किं भवति? कृ इति कार्, कृ इति ऋकारस्य स्थाने आर् आदेशः भवति। अकार सु ईत् इति अस्ति। तदनन्तरम् आदेशप्रत्ययोः इति कृत्वा सकारस्य प्रत्ययस्य मूर्धन्यादेशः अकार्षीत् इति रूपम्। अवगतं वा? अहार्षीत् कः धातुः अत्र? अहार्षीत् रुहरति, हृङ्हरणे। अस्तु। अचैषीत् चीञ्चयने। अनैषीत् नीनय। अलावीत् लुञ् छेदने। अस्तावीत् ष्टुञ् स्तुतौ अस्तावीत्। अत्र सर्वत्र किं किम् अस्ति? किम् अत्र मुख्यं? वृद्धिशब्दमुच्चार्य अत्र परस्मैपदपरे सिचि परे वृद्धिः विधीयते। इगन्तस्यैव अङ्गस्य वृद्धिर्भवति। सर्वम् इगन्तमस्ति। हृ ऋकारान्तम् इक्, चीचयने इकारान्तम् इक्, नीनये इकारान्तम् इक्, लू उकारान्तम् इक्, ष्टुञ् उकारः इक्। एवं च इगन्तकारणेन वृद्धिर्भवति। अस्तु वा? अवगतं वा? आं महोदय, अवगतम्। एवं एतत् सर्वं तदेव। एवम् अहार्षेत अनैषेत अचैषेत अलावेत एतत् सर्वम् एतेन नियमेन ये अनिगन्ताः तेषां न वृद्धिः। एतेन नियमेन इको गुणवृद्धि इति परिभाषायाः बलात् ये अनिगन्ताः भवन्ति, इगन्ताः न भवन्ति, तेषां न वृद्धिः। अवगतं वा? एते इगन्ताः सन्ति अतः वृद्धिः। यदि अनिगन्ताः स्युः, उदाहरणार्थम् अच् इति धातुः, अर्चपूजायाम् इति धातुः अस्ति वा? अर्चपूजायाम् इति धातुः। अस्य चकारस्य वृद्धिः नैव भवति। यदि इयं परिभाषा न स्यात्, इको गुणवृद्धिः इति सूत्रं न कृतं स्यात् सूत्रकारेण, तर्हि चकारः तालुस्थानिकः, तस्य स्थाने तालु सदृशः ऐकारः भवति इति कृत्वा अरैषीत् इति किमपि स्यात् रूपं। चकारस्य स्थाने ऐकारादेशः स्याद् वा? अङ्गस्य वृद्धिर्भवति। अङ्गं कीदृशम् अङ्गं? सर्वम् अङ्गं। यद्यदङ्गम् अङ्गसंज्ञया यद्यदस्ति तत् सर्वस्य स्थाने वृद्धिर्भवति इति कृत्वा चकारस्यापि वृद्धिः स्यात्। इदानीम् इकः अङ्गस्यैव भवति वृद्धिः, अन्यस्य अङ्गस्य न भवति इति नियमात् अर्च इति चकारस्य स्थाने वृद्धिर्न भवति। व्यञ्जनान्तानाम् अङ्गानां त्यागः भवति, इगन्तानामेव सङ्ग्रहः, अनिगन्तानां त्यागः भवति। अवगतं वा?
पृष्टव्यं किमपि अस्ति वा? नास्ति महोदय। नास्ति वा? सर्वम् तस्य अवगतं? चिन्तनम् आवश्यकमस्ति। अवगतं तु सर्वं, परन्तु तस्य मनसि स्थापितव्यमस्ति, एतत् तु आवश्यकम्। इदानीं भवद्भ्यः एकं होम्वर्क् दास्यामि। एतत् सर्वम् यदस्ति अहार्षीत् अचैषीत् इत्यादि तेषां सर्वेषां प्रक्रियां कुर्वन्तु। रूपं सर्वं लिखन्तु। इयं परिभाषा कथं प्रवर्तते तत्र एतावत्पर्यन्तं किं किं जातं नाम कुत्र कुत्र इयं परिभाषा गच्छति कुत्र नैव गच्छति। उदाहरणार्थम् एकं कोष्टकं मया अत्र लिखितं वर्तते, दृश्यते वा? परिभाषा कोष्टकम् इति। एवं किमपि कोष्टकं कुर्वन्तु भवन्तः सर्वे, मां प्रेषयन्तु। एतत् दिङ्मात्रं, सर्वम् अत्र प्रदर्शितं नास्ति। एवं किमपि कुर्वन्तु, तेन भवतां कृते ऐडिया स्थितं भवति। उदाहरणार्थं मिदेर्गुणः। मिदेर्गुणः, अत्र गुणः संज्ञया विधानमस्ति वा? अस्ति। गुणः इत्युक्तः तत्र गुणस्य विधानमस्ति। गुणः। इदानीं मिदेः अवयवस्य कस्य स्थाने गुणः भवति इति स्थानिनियमः अस्ति वा? नास्ति। नास्ति, स्थानिनियमः नास्ति, स्थाननिर्देशः नास्ति। इदानीं किं करोति? इयं परिभाषा प्रवर्तते वा न वा? प्रवर्तते। तेन किं भवति? मिदेः इकः गुणः भवति। मिदेरङ्गस्य अवयवभूतस्य इकः स्थाने गुणो भवति। इदानीं गुणः कुत्र भवति? दकारस्य भवति वा इकारस्य भवति वा? मि इत्यत्र इकारस्य। इकारस्य रूपं किं भवति? मेद्यति इति। मेद्यति। मैद्यति। मेद्यति। न न न, मेद्यति गुणः भवति, वृद्धिः न भवति। इकारस्य स्थाने गुणः। त्यदादीनामः। त्यदादीनामः, अत्र गुणस्य विधानमस्ति, परन्तु संज्ञया विधानमस्ति वा? नास्ति। स्थानिनिर्देशः अस्ति वा? तदपि नास्ति। अस्मिन्नेव स्थाने भवति इति किमपि नियमः तत्रापि नास्ति। सूत्रं प्रवर्तते वा इक् परिभाषा? न प्रवर्तते। संज्ञया विधानं नास्ति इति कारणेन इक् परिभाषापि नैव गच्छति, लिङ्गं नास्ति। यदादीनां गुणः इति चेत् इदं सूत्रं प्रवृत्तं स्यात्। यदादीनाम् अह इति खलु सूत्रम्, अतः इदं सूत्रं नैव प्रवर्तते। अवगतं वा? स्पष्टं महोदय, परन्तु सूत्रं कुत्रतः? भवन्तः सर्च् इंजिन् यद्यपि अस्ति अत्र गुणः इति सर्च् कुर्वन्तु। यत्र यत्र गुणः अस्ति अष्टाध्यायीयतः न स्मर्यते, तदर्थं गुणः इति टैप् कुर्वन्तु, वृद्धिः इति टैप् कुर्वन्तु। टङ्किते सति सर्वेषां वृद्धिविधायकानां सूत्राणां सङ्ग्रहः दृश्यते तत्र। तत्र पश्यन्तु किं स्थानिनियमः अस्ति वा, संज्ञया विधानम् अस्ति वा। अकारः इति उच्चारयतु, अह इति उच्चारयतु, अह इति टङ्कनं कुर्वन्तु, आ इति टङ्कनं कुर्वन्तु, ऐ इति टङ्कनं कुर्वन्तु। ऐ इत्युक्ते ऐकारस्य विधानं यद्यत्र अस्ति, औकारस्य विधानं यत्र यत्र अस्ति तत्सर्वं तत्र आयाति। तत्र पश्यन्तु इदं सूत्रं तत्र प्रवृत्तिमर्हति वा नार्हति वा। एतद्वयं स्पष्टमस्ति वा? एवं किमपि कोष्टकं कुर्वन्तु, यत् भवते उपयोगाय भवति, भवद्भ्यः उपयोगाय भवति कोष्टकम्। अवगतं वा? भवतु। Application will be easier then if we do this. मां प्रेषयन्तु। आमां वाट्साप् ग्रुप् मध्ये प्रेषयन्तु। मिलामः। धन्यवादः। राम राम राम। धन्यवादः। धन्यवादः।